एकदन्तशरणागतिस्तोत्रम्। एकदन्तं शरणं व्रजामः। देवर्षे ऊचुः सदात्मरूपं सकलादिभूतं मायिनं सोऽहं चिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं भेदभेदादिविहीनमाध्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतः स्वमायया संरचितं च विश्वं तुरीयकं हयात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमर्त्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं हयुभैत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसार्तिवक्कं स्वप्नमनन्तमाध्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनतपसा गणेश सुसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया च तेध तमेकदन्तं शरणं व्रजामः। त्वदाज्ञातेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्नमयं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रदजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्न च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव श्रीप्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञापालक एकविष्णुः त्वदाज्ञा संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञा भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्धः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा शेषधराधरो वै यदाज्ञा मोहप्रदश्च कामः यदाज्ञा कालधरो यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञा वाति विभाति वायुर्यदाज्ञा गिञ्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञा सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समदुवाच। एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तृष्णीं भावं प्रपद्धैव न नृतुहर्षसंयुतः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्तुवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः सर्षिगणः किल वरदोऽहं वृणोत वो दास्यामि मनसीप्सितं। भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वकलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मरणोच्चाटनादिनी राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवे च बन्धहीनता। 21 वारं यः श्लोकानेवैकविंशतिन् पठे च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वर्थविजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। एकदन्तं शरणं व्रजामः। देवर्षय ऊचुः। सदात्मरूपं सकलादिभूतं मायिनं सोऽहं चिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं भेदभेदादिविहीनमाध्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं हयात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमर्त्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं हयुभैत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसार्तिवकं स्वप्नमनन्तमाध्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनतपसा गणेश सुसिद्धिरूपं विविधं बभूव। सदैकरूपं कृपया च तेऽध तमेकदन्तं शरणं व्रजामः। त्वदाज्ञातेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रदजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्न च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव श्रीप्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञापालक एकविष्णुः त्वदाज्ञा संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञा भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्धः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणा दिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणा दिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा शेषधराधरो वै यदाज्ञा मोहप्रदश्च कामः यदाज्ञा कालधरो यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञा वाति विभाति वायुर्यदाज्ञा गिञ्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञा सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समदुवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तृष्णीं भावं प्रपद्धैव न नृतुहर्षसंयुतः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्तुवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः सर्षिगणः किल वरदोऽहं वृणोत वो दस्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्व कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मरणोच्चाटनादिनी राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवे च बन्धहीनता। 21वारं यः श्लोकानेवैकविंशतिन् पठे च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वर्थविजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। एकदन्तं शरणं व्रजामः। देवर्षे ऊचुः सदात्मरूपं सकलादिभूतं मायिनं सोऽहं चिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं भेदभेदादिविहीनमाध्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं हयात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमर्त्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं हयुभैत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसार्तिवक्कं स्वप्नमनन्तमाध्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनतपसा गणेश सुसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया च तेध तमेकदन्तं शरणं व्रजामः। त्वदाज्ञातेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्नमयं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रदजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्न च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव श्रीप्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञापालक एकविष्णुः त्वदाज्ञा संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञा भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्धः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा शेषधराधरो वै यदाज्ञा मोहप्रदश्च कामः यदाज्ञा कालधरो यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञा वाति विभाति वायुर्यदाज्ञा गिञ्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञा सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समदुवाच। एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तृष्णीं भावं प्रपद्धैव न नृतुहर्षसंयुतः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्तुवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः सर्षिगणः किल वरदोऽहं वृणुत वो दास्यामि मनसीप्सितं। भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्व कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मरणोच्चाटनादिनि राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवे च बन्धहीनता। 21 वारं यः श्लोकानेवैकविंशतिन् पठे च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वर्थविजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। एकदन्तं शरणं व्रजामः। देवर्षय ऊचुः। सदात्मरूपं सकलादिभूतं मायिनं सोऽहं चिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं भेदभेदादिविहीनमाध्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं हयात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमर्त्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं हयुभैत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसार्तिवक्कं स्वप्नमनन्तमाध्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनतपसा गणेश सुसिद्धिरूपं विविधं बभूव। सदैकरूपं कृपया च तेध तमेकदन्तं शरणं व्रजामः। त्वदाज्ञातेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रदजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्न च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव श्रीप्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञापालक एकविष्णुः त्वदाज्ञा संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञा भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्धः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणा दिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणा दिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा शेषधराधरो वै यदाज्ञा मोहप्रदश्च कामः यदाज्ञा कालधरो यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञा वाति विभाति वायुर्यदाज्ञा गिञ्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञा सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समदुवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तृष्णीं भावं प्रपद्धैव न नृतुहर्षसंयुतः स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्तुवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः सर्षिगणः किल वरदोऽहं वृणोत वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वकलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मरणोच्चाटनादिनी राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवे च बन्धहीनता। 21वारं यः श्लोकानेवैकविंशतिन् पठे च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वर्थविजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। एकदन्तं शरणं व्रजामः। देवर्षे ऊचुः सदात्मरूपं सकलादिभूतं मायिनं सोऽहं चिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं भेदभेदादिविहीनमाध्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं हयात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमर्त्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं हयुभैत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। तत्सत्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसार्तिवकं स्वप्नमनन्तमाध्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनतपसा गणेश सुसिद्धिरूपं विविधं बभूव सदैकरूपं कृपया च तेध तमेकदन्तं शरणं व्रजामः। त्वदाज्ञातेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्नमयं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रदजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्न च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव श्रीप्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञापालक एकविष्णुः त्वदाज्ञा संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञा भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्धः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञा शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञा शेषधराधरो वै यदाज्ञा मोहप्रदश्च कामः यदाज्ञा कालधरो यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञा वाति विभाति वायुर्यदाज्ञा गिञ्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञा सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समदुवाच। एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तृष्णीं भावं प्रपद्धैव न नृतुहर्षसंयुतः। स तानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्तुवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः सर्षिगणः किल वरदोऽहं वृणुत वो दस्यामि मनसीप्सितं। भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वकलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मरणोच्चाटनादिनी राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवे च बन्धहीनता। 21वारं यः श्लोकानेवैकविंशतिन् पठे च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वर्थविजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च।